अथ ज्ञानपादोदकस्थलम् तदैक्यसम्पदानन्द ज्ञानं ज्ञानगुरुर्मतः तत्सामरस्यं शिष्यस्य ज्ञानपादोदकं विदुः अविद्याराहुर्निर्मुक्तो ज्ञानचन्द्रः सुनिर्मलः प्रकाशते पराकाशे परानन्दमहाद्युतिः अज्ञानमेघनिर्मुक्तः पूर्णज्ञानसुधाकरः आनन्दजलधेर्वृद्धिम् अनुपश्यन् विभासते ज्ञानचन्द्रोदये जाते ध्वस्तमोहतमो भराः पश्यन्ति परमां काष्ठां योगिनः सुखरूपिणीम् मायारजन्या विरमे बोधसूर्ये प्रकाशिते निरस्तसर्वव्यापारः चित्रं स्वपिति संयमी अनाद्यविद्या विच्छित्ति वेलायां परयोगिनः प्रकाशते परानन्दः प्रपञ्चेन विना कृतः नित्यानन्दे निजाकारे विमले परतेजसी विलीनचेतसां पुंसां कुतो विश्वविकल्पना कुतो ब्रह्मा कुतो विष्णुः कुतो रुद्रः कुतो रविः साक्षात्कृतपरानन्द ज्योतिषः साम्यकल्पना अपरोक्षपरानन्द विलासस्य महात्मनः ब्रह्म विष्णुवादयो देवा
विष्णुवादयो देवा विशेषाः सुखबिन्दवः विशेषाः सुखबिन्दवः यन्मात्रा सहितं लोके यन्मात्रा सहितं लोके वाञ्छन्ति विषयं नराः वाञ्छन्ति विषयं नराः तदप्रमेयमानन्दम् तदप्रमेयमानन्दम् परमं को न वाञ्छति परमं को न वाञ्छति इति ज्ञानपादोदकस्थलम्।